पिताभ्याम सदा आकाश मातृभ्याम अनम नमः। अंगूठे से तिलक लगाते हुए पढ़े, लगाओ अंगूठे से समाल बंदम गोंदो नमः। फूल चढ़ाते हुए पढ़े। अर्घो नमा पुष्पम नमा। इष्ट देवता का ध्यान करते हुए पढ़े। इष्ट देवता पाय बकार समर्प्यामे नमः। यमन टोकरन पे त्राव सारने चावल बे पोश वर्गाना सारने टोकरन पे यस्मिन् व्यस्ति क्षेत्र क्षेत्र बालाय गमनाय ख्याम क्षेत्र पत अनम नमः। राम राष्ट्र पत नम अनम नमः। सर्वव्यावर्पति पुष्टि पुष्टिपति विद्या। तो इष्ट देवता का ध्यान करके फूल चढ़ाते हुए पढ़िए। चौथा चतुष्पद आपा नैविस्मि सर्वस्वस्था सर्व भगवंतां पर्पे नैविस्मि रक्षा मां शरणागतम। अंबुर्भ्याम जानभ्याम प्राणभ्याम शरचा वरचा मनसा ईशचा नमस्कार में नमो नमः। लाग टेक ना तो करो सा ये।